गणेश कवचम् ईश्वर वाच शृणु वक्ष्यामि कवचम् सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटान् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतेऽपि सम्मोहो भ्रूजुगे पातु भ्रूमध्ये च गुणाधिप गणक्रीडाश्चतुर्युग नासायं गणनायक गणक्रीडाचितः पातु वदने सर्वसिद्धये जिह्वायं सुमुखः पातु ग्रीवायं दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाशश्च वक्षसि गुणानायकः पातु बाहुजुग्मे सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बिके लम्बोदरः सदा पातु गुह्यदेशे ममारुण व्याजयज्ञोपवीतिमं पातु पादजुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिप दारिद्र्य सर्वदा पातु सर्वाङ्गे गणनायक जाहिदं प्रपठ्यनित्यं गणेशस्य महेश्वर कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादय पठनधारुणादेव नाशमायान्ति तत्क्षणान् धनधान्यकरं देवी कवचं सुरपूजितं समो नास्ति महेशानि त्रैलोक्ये कवचस्य च दारिद्र्यस्य महेशानि कवचस्य च भूतले किमनहिरसदालापैः यत्रायुर्वयतामिता इति श्रीविश्वसारतन्त्रे गणेशकवचं समाप्तम्।